देवता देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्तानां वरदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये आन्त्रमालाधरं शङ्खा चक्राब्जायुधारिणं श्रीनृसिंहं महावीरं नमामीरुणमुक्तये स्मरणात् सर्वपापघ्नं कद्रूजाविशनाशनं श्रीनृसिंहं महावीरं नमामीरुणमुक्तये सिंहनादेन महता दिग्दन्तीभयनाशनम् श्रीनृसिंहं महावीरं नमामीरुणमुक्तये प्रह्लादवरदं श्रीशं दैत्येश्वरविदारणं श्रीनृसिंहं महावीरं नमामीरुणमुक्तये क्रूरग्रहैः पीडितानां भक्तानामभयप्रदं श्रीनृसिंहं महावीरं नमामीरुणमुक्तये वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये य इदं पठते नित्यं। ऋणमोचनसंहितम् अनृणी जायते सद्यो धनं शीघ्रमवाप्नुयात् इति श्रीवादिराजयति प्रोक्तं श्रीनृसिंहपुराणस्थम् ऋणमोचनस्तोत्रम्